पत्राणि काञ्चनाभानि रत्नबीजफलानि च पत्राणि काञ्चनाभानि रत्नबीजफलानि च दशयोजनगन्धो हि प्रसर्पति समन्ततः दशयोजनगन्धो हि प्रसर्पति समन्ततः तद्वनं रक्षितं राजन् वसन्ते नर्तनानिशम् तद्वनं रक्षितं राजन्वसं ते नर्तूनानिशम् पुष्पसिंहासनासीनः पुष्पच्छत्रविराजितः पुष्पसिंहासनासीनः पुष्पच्छत्रविराजितः पुष्पूषाभूषित पुष्पा सव विघू पुष्पूषाभूषित पुष्पा सव विघूर्णि मधुश्रीमाधवश्रीच भार्ये तमते मधुश्रीर्माधवश्रीच भार्ये तमते क्रीडत स्मेरवदने वदने सुमस्तबककन्दुकैः क्रीडत सुमस्तबककन्दुकैः अतीवरम्यं विपिनं मधुस्रावी समन्ततः अतीवरम्यं विपिनं मधुस्रावी समन्ततः दशयोजनपर्यन्तं कुसुमामोदवायुना दशयोजनपर्यन्तं कुसुमामोदवायुना पूरितं दिव्यगन्धर्वैः साङ्ग नैर्गानलोलुपैः पूरितं दिव्यगन्धर्वैः साङ्ग नैर्गानलोलुपैः